జై శ్రీకృష్ణ శ్రీమన్నారాయణేమో ఆరో దశకం. ఏవం చతుర్దశ జగన్మయతాం గతస్య పాతాళమీశ తవ పాదతలం వదంతి పాదోర్ధ్వదేశమపి దేవరసాతలంతే ఖల్పద్వయం ఖలు మహాతలమద్భుతాత్మన్ జంఘే తలాతలమథో సుతలాంచ జాను किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्घनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहास्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दच्छन्दांसि केशवघनस्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणास्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोत्तरोष्टौ तारागणाश्चरदनः शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश सकुन्तपङ्क्तिः सिद्धाधयस्वरगणाः मुखरन्ध्रमग्निः देवाभुजाः स्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षा कुक्षिः समुद्रनिवहाः वसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखाः गमनन्तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाढ्यत्सरित्समुदयस्थरवश्चरोमः जीयादिदं वपुरनिर्वचनीयमीशा ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमापुः तस्यान्तरात्मवपुषे विमलात्मने ते వాతాలయాధిపనమోస్తు నిరుంధిరోగాన్. విరాట్ పురుషుని జగదాత్మతత్వము అను ఆరవ దశకం సమాప్తము. శ్రీకృష్ణాయ పరబ్రహ్మణే నమః. నారాయణ అఖిల గురో భగవన్ నమస్తే. జై శ్రీకృష్ణ.